ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। निधाय हृदविश्वेशं विधाय गुरुबन्धनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः। विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य गिरां गुरुं टीकां शिशुहितां कुरुवे तर्कसङ्ग्रहदीपिकां वंदे गुरुं शिवं साम्बं दक्षिणामूर्तिमव्यजं यद्वन्दनेन मन्दोऽपि विन्देत् गुरुसमानताम्। तत्र अनुपलब्धेः प्रमाणान्तरत्वं न सम्भवति इति यः ग्रन्थः नाम दीपिकायाम् उक्तः तस्य व्याख्यानं पठनीयम् अवशिष्टमस्ति। तत्र ननु अनुपलब्धेः प्रमाणान्तरत्व अनङ्गीकारे घटोपलब्धिदशायां तदभाव प्रत्यक्षापत्तिः इति। भाट्टस्य नाम भाट्टमीमांसकाः नाम मते अनुपलब्धिः प्रमाणान्तरं मीमांसकानां मते इत्येव वक्तुं शक्यते। तत्र भाट्टानाम् एवम् आशंका भवति यदि अनुपलब्धेः प्रमाणान्तरत्वं नाङ्गीक्रियते अनुपलब्धिः अपि प्रमाणान्तरं नाम स्वतन्त्रं प्रमाणम् इति अभावप्रत्यक्षं प्रति अनुपलब्धिः स्वतन्त्रं प्रमाणम् इति यदि नाङ्गीक्रियते तदा घटोपलब्धिदशायां कुतः घटाभावप्रत्यक्षं न भवति इति वक्तुं नैव शक्यते। यतः तदानीमपि चक्षुसंयोगः अस्ति एव खलु। अतः चक्षुसंयोगविशेषणता नाम तत्र अभावः तावत् नित्यः अस्ति, नाम अत्यन्ताभावः नित्यः अस्ति, सर्वत्र विद्यमानः नित्यः अस्ति इति कृत्वा कुतः वा घटाभावस्य प्रत्यक्षं घटप्रत्यक्षदशायां न भवति इति वक्तुं नैव शक्यते। मम मते नाम भाट्टमते तु अनुपलब्ध्यात्मक प्रमाणान्तराभावात् नापत्तिः। अनुपलब्ध्यात्मक प्रमाणान्तरं नास्ति घटोपलब्धिदशायां। यतः घट उपलब्ध्यभावः एव तत्र प्रमाणं भवति। तादृश घटोपलब्ध्यभावात्मक अनुपलब्धिरूप स्वतन्त्र प्रमाणस्य अभावात् न हि घटाभावस्य प्रत्यक्षं घटोपलब्धिदशायां संभवति इति। एतादृश आपत्तिवारणार्थम् अनुपलब्धेः स्वातन्त्र्यं प्रमाणम् अङ्गीकर्तव्यम् इति भाट्टशङ्कां परिचिहीर्षुः। योग्यानुपलब्धेः इन्द्रियसहकारित्वमात्रेणैव निर्वाहे अतिरिक्तप्रमाणत्वं न सम्भवति इत्याह। तथा च इति चेत् तत्र अवश्यं नैयायिकमतेऽपि अनुपलब्धिः योग्यानुपलब्धिः तत्र योग्यत्वम् अपि किञ्चिदिव निवेशनीयं। तथा च योग्यानुपलब्धेः प्रमाणान्तरत्वं विना इंद्रिय सहकारित्वमेव अभावप्रत्यक्षे इंद्रियमेव करणं तत् सहकारी च भवति अनुपलब्धिः इति अंगीकारेणैव अभाव अथवा घटोपलब्धिदशायाम् अनुपलब्ध्यात्मक सहकार्यकारण विशिष्टम् इंद्रियं न भवति इत्यतः एव तत्र घटोपलब्धिदशायां घटाभाव प्रत्यक्षवारण संभवे अतिरिक्त प्रमाणत्वं तु अस्य नाङ्गीक्रियते। तेन सूत्रविरोधः स्यात् इति तत्र समाधानं दीयते। तत्र यद्यत्रेत्यादिना यद्यत्र घटः अभविष्यत् तर्हि भूतलमिव द्रक्ष्येत तद्दर्शनाभावान् नास्ति इति तर्कित प्रतियोगि सत्व विरोध्यनुपलब्ध्य अनुपलब्धि सहकृतेनेव इंद्रियेण अभाव ज्ञानोत्पत्तौ अनुपलब्धेः प्रमाणान्तरत्व असंभवात् इति अत्र उक्तमस्ति। अत्र चक्षुसंयोगादिमद् भूतले तर्कस्य आपादकाभावसाधक विपर्यय प्रतियोग्यापादकत्वरूपं विपर्यये तत्कोटि पर्यवसायित्वं दर्शयति दर्शनाभावात्। तत्र किं ज्ञातव्यम् अस्माभिः इत्युक्तौ आपादकाभावसाधक विपर्यय प्रतियोग्यापादकत्वम् इदम् आपाद्यकत्वं विपर्यय प्रतियोग्यापाद्यकत्वम् इदमेव तर्कस्य तत्कोटि पर्यवसायित्वं नाम। अत्र साधारणतया कुत्र इदं प्रसिद्धम् आपादकाभावसाधक विपर्यय इत्यादिकं तर्कस्य कुत्र प्रसिद्धिरित्युक्तौ यत्र अप्रयोजकशङ्का क्रियते वह्निमान् धूमादित्यत्र किम् अत्र हेतुरस्तु साध्यं मास्तु इति यदा उच्यते तदा अप्रयोजकशङ्कायाः निवारस्तु तर्केणैव भवति इति उच्यते। यद्यत्र वह्निर्न स्यात् तर्हि धूमोऽपि न स्यात् धूमस्तु दृश्यते इत्यतः वह्नेः सत्त्वं सिद्ध्यति। अतः हेतुरस्तु साध्यं मास्तु इत्यप्रयोजकशङ्का न भवति तद्विघटकतर्कस्य सत्त्वात् इति उच्यते।
तत्रापि इदमस्ति वा न वा इति तत्र आदौ साधने नाम ज्ञातव्यम्। आपादक अभावः, आपादकं नाम किं, तत्र किम् आपाद्यते अस्माभिः, वह्निर्मास्तु इति। आपादकम्, आपादकः वह्न्यभावः, तस्य अभावः वह्निः। वह्नेः साधकः यः विपर्ययः, विपर्ययः नाम अभावः। वह्नि साधकः अभावः कः भवितुमर्हति? धूमाभाव अभावः, धूमस्वरूपः अभावः। नाम धूमाभावाभावः धूमस्वरूपः, द्वितीयाभावः प्रतियोगिस्वरूपः। तर्हि आपादकस्य वह्न्यभावस्य अभावसाधकः यः विपर्ययः धूमाभावाभावः, तत्प्रतियोगी भवति धूमाभावः, तदेव आपाद्यं। तदापाद्यते अस्माभिः। किम्? यद्यत्र वह्निर्न स्यात् तर्हि धूमोऽपि न स्यात्, धूमाभावः आपाद्यं भवति। तत्कत्वं तद्विशिष्टं भवति। किं सः तर्कः? तन्न सम्भवति इत्यतः इति तत्र उच्यते। तद्वदेव प्रकृतेऽपि किमस्ति? प्रकृते यद्यत्र घटः स्यात् तर्हि भूतलमिव द्रक्ष्येत इत्याकारकतर्के आपादकः घटः, तस्य अभावः घटाभावः, तस्य साधकः यः विपर्ययः सः भवति घटदर्शनस्य अभावः, तस्य प्रतियोगी घटस्य दर्शनम्, इदमेव आपाद्यम् इति। एतत् कत्वमेव तत्र तर्कस्य अस्ति। इदमेव आपादकाभावसाधक विपर्यय प्रतियोग्यापादकत्वं तर्कस्य। तथा च यस्मिन् तर्के आपादकाभावसाधक अभाव प्रतियोगी आपाद्यं भवति, तादृशस्थले आपाद्य अभावेन हेतुना आपादकाभावे एव पर्यवसानं भवति। इदमेव तत्कोटिपर्यवसायित्वं नाम। तथा च प्रकृते आपाद्यं किमस्ति? दर्शनम् अस्ति। आपाद्य अभावेन हेतुना, दर्शना अभावेन हेतुना तत्र किं घटस्य अभावः सिद्ध्यति। आपादकः घटः, तदभावः तत्र सिद्ध्यति इत्येवं रूपेण अत्र किं साध्यते, तर्केण साध्यते। तद्दर्शनाभावान् नास्तीति नाम तर्किता, तदेव उच्यते। तर्किता आपादिता प्रतियोगिनः घटादेः सत्वस्य, सत्वप्रसक्तेः विरोधिनी या उपलब्धिः, तत्प्रतियोगिकः अभावः अनुपलब्धिः तत्सहकृतेन इन्द्रियेण तर्कित प्रतियोगि सत्व प्रसंजन प्रसंजित प्रतियोगिकत्वम् इति वा उच्यते। तर्कित तदेव तर्कित प्रतियोगि सत्व विरोध्यनुपलब्धित्वं, विरोध्यनुपलब्धि सहकृतेन इन्द्रियेण, विरोधित्वम् उपलब्धौ तदभावः अनुपलब्धिः इति प्रकृते आशयः। विरोधित्व विशेषणम् उपलब्धेः अनाहार्यत्व सूचनाय। विरोधित्वं नाम प्रतियोगि सत्व विरोधिनीया उपलब्धिः इत्यनेन तत्र अनाहार्यत्वम्, अनाहार्यः आहार्य ज्ञानं नाम किं भवति? यत्र तदभावयोः उभयोरपि विषयता, नाम घटाभाववत् भूतलं घटवत् इति यत्र घटाभावस्य घटस्यापि उभयोरपि विषयता भवति तद्भवति आहार्य ज्ञानं, तत् भिन्नं भवति अनाहार्य ज्ञानं। तत्सूचनाय एव तत्प्रकृते विरोधित्वम् इति विशेषणं दत्तम्। प्रतियोगि सत्तापादनापादितः उपलम्भ प्रतियोगिकत्वरूप योग्यता विशिष्ट अनुपलब्धि सहकृतेनेति तु परमार्थः। नाम प्रतियोगि सत्ता आपादन आपादितः उपलम्भ प्रतियोगिकः अभावः, नाम तत्र योग्यानुपलब्धि, न केवलम् अनुपलब्धि मात्रं। यदि अंधकारे घटस्य दर्शनं न संभवति तदा किं वक्तुं शक्येत? किम् अस्माभिः घटाभाव प्रत्यक्षं भवति इति, अत्र घटो नास्ति इति वक्तुं शक्यते वा इत्युक्तौ तथा न। नाम घटस्य दर्शने यद्यदपेक्षते, किमपेक्षते? आलोक संयोगः अपेक्षते, उद्भूतरूपम् अपेक्षते, महत्त्वम् अपेक्षते, सन्निकर्षः अपेक्षते। तथा च एतेषां नाम एतत् कारणकलापस्य सर्वस्यापि, यस्य कारणकलापस्य सर्वस्यापि सत्वे प्रतियोगिनः प्रत्यक्षं संभवति, तादृश कारणकलापे सत्वे एव यदि प्रतियोगिनः उपलब्धिः तत्र न भवति तदानीमेव अभाव प्रत्यक्षं भवति। तर्हि इदमेव तत्र योग्यता इत्यनेन तत्र अभिप्रेतम् अस्ति। आलोक संयोगादि सहकारी कारणानां सत्वे नाम यदि घटस्य उपलब्धिर्न स्यादिति खलु तदा एव आपादनं
संभवति। यद्यत्र घटस्यादिति कदा आपादयितुं शक्यते कुत्र वा आपादयितुं शक्यते इत्युक्तौ निखिल कारण कलापे सत्वे एव। अंधकारे यद्यत्र घटस्यादित्यापादनमेव न संभवति। अतः न केवलम् उपलब्ध्यभावात्मक अनुपलब्धि मात्रं न सहकारी कारणम् अपितु योग्यानुपलब्धिः तत्र सहकारी कारणं भवति इति तत्र उच्यते। आलोक संयोगाद्यसत्वदशायां यद्यत्र घटस्यात् तर्हि उपलभ्येत इत्यापादन असंभवेन योग्यानुपलब्ध्यभावात् न तत्र घटाभाव प्रत्यक्षमिति संक्षेपः। अतः योग्यानुपलब्धि सहकृतमेव इन्द्रियम् अभाव प्रत्यक्षे कारणम् इति अंगीकर्तव्यम् इति। केचित्तु तर्कित प्रतियोगि सत्व विरोध्यनुपलब्धि इति अस्ति खलु। तत्र पूर्वं तु तर्किता नाम तर्किता किम आपादिता प्रतियोगिनः घटादेः सत्वस्य विरोधिनीया उपलब्धिः तदभावः अनुपलब्धिः इत्युक्तं। केचित्तु इत्यादिना तु सत्व प्रसक्तेः विरोधिनीया अनुपलब्धिः इति तैरुच्यते। तत्र विरोधित्वम् अनुपलब्धावेव विशेषणं कैश्चित् उच्यते। तदेव उच्यते केचित् तर्किते इत्यादि। तर्कितम् आरोपितं यत् प्रतियोगिसत्वं तद् विरोधिनी या अनुपलब्धिः प्रतियोगिसत्वस्य विरोधिनी अनुपलब्धिः तत् सहकृतेन इति तैरुच्यते। एतावता प्रतियोगिसत्वरूप कारण अभाव प्रयोज्यः उपलब्ध्यभावः अभाव प्रत्यक्षय कारणं न त्वितर कारण विरह प्रयोज्य उपलब्ध्यभावः इति सूचितं। तथा च प्रकृतेपि प्रतियोगि सत्वरूपं यत् कारणं प्रतियोगी अस्ति चेदेव खलु उपलब्धिर्भवति। तर्हि प्रतियोगी किमर्थं प्रत्यक्षं प्रति विषयस्य कारणत्वं। यदि घटः एव न स्यात् तर्हि घटस्य प्रत्यक्षं संभवति वा न संभवति। तथा च प्रतियोगी सत्वरूप कारण अभाव प्रयोज्यः उपलब्ध्यभावः प्रत्यक्षाभावः अभाव प्रत्यक्षे कारणं न त्वितर कारण विरह प्रयोज्य उपलब्ध्यभावः इति सूचितं। नाम अनेन किं केचन्मतानुसारेण तु प्रतियोगी सत्व विरोधिनी अनुपलब्धिः इति इत्यनेन अत्र प्रतियोगी सत्ता एव उपलब्धौ मुख्यं कारणं तदभावादेव प्रतियोगिनः प्रत्यक्षं न संभवति तन्न संभवति इति उपलब्ध्यभावः एव तत्र अनुपलब्धौ कारणं न तु अतिरिक्तम् इति केषाञ्चन मतं। किन्तु अत्र पूर्वोक्तरीत्या अंधकारे आपादनं तु न संभवति इत्यादिकं तु अस्त्येव। अतः पूर्वोक्तमतमेव समीचीनमिति सूचितं केचित्तु इत्यादिना। अतएव अंधकारे उपलम्भाभाव सत्वेपि न घटाभाव प्रत्यक्षम् इत्याहुः जातम्। नन्वभाव प्रमायाम् इन्द्रियस्य करणत्वम् अनुपलब्धेः सहकारित्वं च त्वया कल्पनीयम् तदपेक्षया अनुपलब्धेरेव करणत्वकल्पनं वरम् इत्याशंक्य अभाव अधिकरण भूतल प्रत्यक्षे इन्द्रियस्य अवश्यमपेक्षणीयतया क्लुप्तेनैव इन्द्रियकरणत्वेन अभाव प्रत्यक्षोत्पत्तौ अनुपलब्धेः विजातीय प्रमितिकरणत्वकल्पनम् अयुक्तम् इत्याह अधिकरणेनेति। अधिकरण ज्ञानार्थम् अपेक्षणीय इन्द्रियस्यैव करणत्वोपपत्तौ अनुपलब्धेः करणत्वायोगात्। तर्हि पूर्वपक्षिणा तत्र किम् आशंक्यते इत्युक्तौ त्वयापि नाम अभाव प्रमायाम् इन्द्रियस्य तु करणत्वं यैः कल्पितं। नाम नैयायिकैः तत्र इन्द्रियस्य करणत्वं कल्पनीयमस्ति अतिरिक्ततया अनुपलब्धेः सहकारी कारणत्वमपि कल्पनीयमस्ति। यतः अनुपलब्धि सहकृतमेव इन्द्रियम् अभाव प्रत्यक्षे कारणं करणम् इति वा उच्यते। तर्हि इन्द्रियस्यापि करणत्वम् अंगीकर्तव्यम् अनुपलब्धेः सहकारी कारणत्वं च कल्पनीयम् इति गौरवम्। तदपेक्षया यैः अनुपलब्धेः प्रमाणान्तरत्वम् अंगीक्रियते तेषां मते तु इन्द्रियं तु नापेक्षते। तत्र केवलम् अनुपलब्धिरेकमेव अतिरिक्तं प्रमाणमिति कल्प्यते चेदेव तत्र लाघवमस्ति। द्वयोः नाम एकस्य करणत्वम् अपरस्य सहकारित्वम् इति कल्पनस्य अपेक्षा अत्र नास्ति। केवलम् एकस्यैव करणत्वकल्पनेनैव अभाव प्रत्यक्षम् उपपद्यते खलु। अतः अत्रैव लाघवमस्ति खलु इति आशंका। तर्हि पूर्वं चिन्तितमस्माभिर्यत् अभाव प्रत्यक्षं कदापि निरालम्बः न भवति। नाम निराश्रितः अभावः कदापि प्रत्यक्ष विषयो न भवति। घटो नास्ति इत्युक्तौ कुत्र नास्ति इत्येव तत्र अवश्यं प्रश्नः भवति।
तस्य समाधानं च देयं भवति। तर्हि भूतले घटो नास्ति, कुड्ये घटो नास्ति इति किमपि तत्र वक्तव्यम्। अधिकरणं किं नाम किमधिकरणकः सः अभावः, अभावस्य अनुयोगी किम् इति तत्र स्पष्टं तत्र अवश्यं वक्तव्यं भवति। यदि नोच्यते चेदपि तत्र आकाङ्क्षा तु तथैव तिष्ठति। तर्हि किं जातम्, अभाव प्रत्यक्षं प्रत्यक्षे अवश्यम् अधिकरणस्य प्रत्यक्षमपि विषयः भवेदेव इति नियमः अस्ति। अधिकरणस्य केन प्रत्यक्षं भवति, तत्र किं करणं भवति, अभाव अधिकरण प्रत्यक्षे अभावस्य यद् अधिकरणं तस्य प्रत्यक्षे किं करणम् इति चेत् येनापि वा येन केनापि वा भवतु तत्र इन्द्रियम् अवश्यम् अपेक्षते इति तु अङ्गीकर्तव्यमेव। तर्हि इन्द्रियस्य अभाव प्रत्यक्षम् इत्यनेन किं जातम् इदानीं, न केवलम् अभावः एव तत्र विषयः भवति, अपि तु अभावस्य अधिकरणमपि विषयः भवति इति इदानीं आगतम्। तर्हि अधिकरणस्य तु तत्र प्रत्यक्षे इन्द्रियम् अवश्यम् अपेक्षते इति निर्विवादः, तत्र तु विवाद एव नास्ति अधिकरण प्रत्यक्षे किम् अपेक्षते इति। तर्हि अधिकरण प्रत्यक्षे तु इदानीम् अभाव प्रत्यक्षं नाम अधिकरण प्रत्यक्षमपि तत्र अन्तर्भूतं, तत्र तु इन्द्रियमेव तत्र करणम् इति तु इत्यस्मिन् अंशे तु विवादः एव नास्ति। तर्हि किं जातं, तर्हि अधिकरण प्रत्यक्षे इन्द्रियम् अवश्यम् अपेक्षते इति यैः अनुपलब्धेः प्रमाणान्तरत्वम् अङ्गीकर्तव्यं तैरपि इदम् अङ्गीकर्तव्यमेव इति संजातं। तर्हि क्लुप्तमेव अस्ति इन्द्रियस्य अधिकरण प्रत्यक्षकरणत्वं यदस्ति, प्रमाकरणत्वं यदस्ति तत्तु क्लुप्तमेव। तर्हि तस्यैव अभाव प्रत्यक्षेपि करणत्वं कल्प्यते, अतिरिक्तस्य स्वतन्त्रस्य करणत्वं तत्र न कल्प्यते इति नैयायिकानां मते लाघवमस्ति। अपि तु सहकारिकारणम् अनुपलब्धिः इति इत्येतावन्मात्रे अत्र किमपि गौरवं नास्ति। यतः प्रत्यक्षेन इन्द्रियं करणमिति तु विवादः नास्ति, किन्तु सहकारिकारणं तु आलोकसंयोगः, महत्त्वम्, उद्भूतरूपम् इत्यादिकं तु यथा अपेक्षते तत्र कोटिषु नाम तत्र कोटौ एव, तत्कोटौ नाम सहकारिकारणकोटौ एव अनुपलब्धेः तत्र निवेशः। सहकारी तु किञ्चित् तु कल्प्यमेव अस्ति, तर्हि तत्रैव अस्यापि अन्तर्भावे तत्र अभाव प्रत्यक्षं सेत्स्यति इत्यतः एवमेव अनयैव रीत्या अभाव प्रत्यक्षोपपत्तौ पुनः अभाव प्रत्यक्षार्थम् अतिरिक्तं प्रमाणं कल्पनीयं। यदा प्रमाणं कल्प्यते तर्हि किं भवति, अतिरिक्तम् अभाव प्रत्यक्षं प्रति प्रमाणं कल्पनीयम् इत्युक्तौ तर्हि पुनः स्वसिद्धांत विरोधादिकं तु सर्वम् आयाति, अतः तस्य अपेक्षा नास्ति इति उच्यते। ननु विशेषण विशेष्य भावाख्यः अतिरिक्त संबंधः कल्पनीयस्त्वयेत्याह विशेष्य विशेषण भावेति तदेव उच्यते। भवतु भवता किमुक्तम्, अभाव प्रत्यक्षे कः सन्निकर्षः कारणं, भवता नाम नैयायिकैः अभाव प्रत्यक्षे विशेषण विशेष्य भावः सन्निकर्षः कारणमित्युक्तं। तर्हि पंच सन्निकर्षेभ्यः अतिरिक्ततया विशेष्य विशेषण भावाख्यः तत्र कश्चन संबंधः कल्पनीयः इति गौरवं तु नैयायिकानामपि मते अस्ति। यथा अत्र तु प्रमाकरणम् अतिरिक्तं नैव कल्पनीयमिति यद्यप्यस्ति, तथापि अतिरिक्तं किञ्चित् तु कल्पनीयमित्येव नैयायिकानां मते अस्ति खलु इति तत्र आशंका। तत्रोच्यते विशेष्य विशेषण भावः विशेषण विशेष्य रूपमेव, तत्र अतिरिक्तं किमपि नास्ति। विशेषण विशेष्य भावः नाम विशेषणत्वं विशेष्यत्वम् इत्येव खलु। विशेषणत्वं किं रूपं, विशेषण रूपं, विशेष्यत्वं किं रूपं, विशेष्य रूपं, विशेष्यं विशेषणं च इदं तु क्लुप्तमेव। विशेष्यं किं, भूतलम्, अधिकरणं यदस्ति अभावस्य तद् भवति विशेष्यं, तत्र विशेषणं भवत्यभावः, उभयोस्तु अङ्गीकारः अस्ति एव। अधिकरणं तु द्रव्ये अन्तर्भवति, अभावस्तु अभावे अन्तर्भवति इति तु इदं तु पूर्वम् अङ्गीकृतं क्लुप्तमेव, अतिरिक्तं किमपि नास्ति। तत् स्वरूपमेव विशेष्यत्वं विशेषणत्वं च इत्येतावतैव अत्र क्रियते। अत्र किमपि अतिरिक्तं कल्पनीयम्, अतिरिक्तः स्वतन्त्र रूपेण किमपि अतिरिक्तं कल्पनीयमिति अत्र नास्ति इति। अत्रेदं बोध्यम् इत्यनेन अत्र किञ्चिदिव विवरणम् अतिरिक्तं किञ्चिदिव उच्यते। अलौकिक नाम प्रत्यक्षस्य निरूपणं तु कृतमस्ति, प्रत्यक्ष कारणीभूत सन्निकर्षाणामपि निरूपणं कृतम्। इदानीं प्रत्यक्षस्य द्वैविध्यं यत् मूले न स्पृष्टं तत् किञ्चिदिव अत्र स्पृश्यते। नाम लौकिकम् अलौकिकम् इति, लौकिक प्रत्यक्षम् अलौकिक प्रत्यक्षम् इति द्वेधा भवति प्रत्यक्षम्। इदानीं तस्य विभागादिकम् इदानीम् अत्र कथ्यते। अत्रेदं बोध्यं प्रत्यक्षं द्विविधं, लौकिकम् अलौकिकं च। लौकिकत्वं च विषयता विशेषः। लौकिक प्रत्यक्षं नाम किम् इत्युक्तौ ये पूर्वोक्ताः षट् सन्निकर्षाः तैः यत् प्रत्यक्षं जायते तल्लौकिक प्रत्यक्षम् इत्युच्यते।
तर्हि लौकिकत्वं किम् इत्युक्तौ विषयता विशेषः। विषयता विशेषः नाम किम् इति चेत् या प्रत्यक्षनिष्ठा विषयता अथवा विषयिता सन्निकर्षप्रयोज्या भवति सा लौकिकविषयता। इदमेव लौकिकत्वं प्रत्यक्षे नाम। विषयता विशेषः इत्यनेन तदेव अत्र अभिप्रेतं। यत् ज्ञानं यत् प्रत्यक्षं सन्निकर्षैः सञ्जातं तत् प्रत्यक्षं लौकिकं तदेव च विषयता लौकिकत्वं च सन्निकर्षप्रयोज्यत्वम् इत्येव अत्र वक्तव्यमस्ति। लौकिके षोडशसन्निकर्षाः कारणं समाप्तम्। अलौकिकप्रत्यक्षे तर्हि सन्निकर्षः अलौकिकप्रत्यक्षे कीदृशसन्निकर्षः अपेक्षते इति चेदुच्यते अलौकिके तु सामान्यलक्षणा ज्ञानलक्षणा योगजधर्मश्चेति त्रिविधप्रत्यासक्तिः। नाम अलौकिकसन्निकर्षः त्रिविधः। ज्ञानलक्षणा किं सामान्यलक्षणा ज्ञानलक्षणा योगज इति उच्यते। सामान्यलक्षणा प्रत्यासक्तिः ज्ञानलक्षणा प्रत्यासक्तिः योगज प्रत्यासक्तिः इति च उच्यते। नाम त्रिविधः सन्निकर्षः अस्ति। तत्र सामान्यलक्षणा धूमत्वादिरूपा तद्ज्ञानरूपा वा। नाम इदानीं सामान्यलक्षणा प्रत्यासत्या किं भवति? सामान्यं नाम किं? सामान्यं नाम अत्र जातिः इति वा वक्तुं शक्यते, अनुगतः धर्मः इति वा वक्तुं शक्यते। सामान्यलक्षणा प्रत्यासक्तिः तत्र लक्षणा शब्दस्य द्वेधा अर्थवर्णनं क्रियते। सामान्यलक्षणा प्रत्यासक्तिरिति समस्तं पदं। सामान्यमेव लक्षणा सामान्यलक्षणा इति एकं। नाम सामान्यरूपा सामान्यात्मिका प्रत्यासक्तिः सामान्यमेव प्रत्यासक्तिः इति एकं व्याख्यानम्। अपरन्तु सामान्यलक्षणा सामान्यस्य लक्षणा नाम ज्ञानं। लक्षणा शब्दस्य ज्ञानमित्यर्थः क्रियते। तदा च सामान्यज्ञानमेव प्रत्यासक्तिः इति द्वितीयमस्ति व्याख्यानं। द्वितीयव्याख्यानमेव सेत्स्यते। तत्र सामान्यलक्षणा प्रत्यासत्या कथं किं तत्र कीदृशम् अलौकिकप्रत्यक्षं भवति इत्युक्तौ इदानीं पश्यन्तु। धूमवह्नोः व्याप्तिः गृह्यते भूयोदर्शनेन इति उच्यते। भूयोदर्शनं तत्र अपेक्षते वा नापेक्षते वा इति पृथक्तया स्थाप्यते चेदपि यदा धूमवह्नोः व्याप्तिर्गृह्यते तदा किम् अस्माभिः तत्र जगति विद्यमान सकलधूमवह्नोः व्याप्तिर्गृह्यते वा इत्युक्तौ कथम् अत्र एकवारं विचारः कार्यः। ययोः धूमवह्नोः ययोः इत्यनेन विशेषतया नाम महानसे विद्यमान धूमवह्नोः अथवा चत्वरे विद्यमान धूमवह्नोः अथवा अन्यत्र बहिः कुत्रचित् भूतले विद्यमान धूमवह्नोः मध्ये एव अस्माभिः प्रत्यक्षं गृह्यते नाम व्याप्तिर्गृह्यते। अस्माकम् इन्द्रियाणाम् इदं सामर्थ्यं नास्ति खलु। असन्निकृष्टपदार्थविषयकप्रत्यक्षजनने तेषां सामर्थ्यं नास्ति। यद् यः विषयः सन्निकृष्टः भवति नाम येन सह इन्द्रियस्य सन्निकर्षः सम्भवति तस्यैव विषयस्य प्रत्यक्षं जनयितुम् अस्य सामर्थ्यमस्ति इति तु निर्विवादः। इत्यत्र तु विवादः नास्ति। तत्र इदानीं पश्यन्तु। किन्तु आदौ तु अस्माकं व्याप्तिः विशेषधूमवह्नोर्मध्ये एव गृह्यते। नाम महानसीयधूमः महानसीयवह्निव्याप्यः चत्वरीयधूमः चत्वरीयवह्निव्याप्यः इत्येवं रूपेणैव अस्माकं व्याप्तिर्गृह्यते। किन्तु एतदनन्तरम् असति बाधके बाधः नास्ति खलु। तर्हि एवमेव रीत्या सकलधूमाः सकलवह्निव्याप्याः इति अनन्तरं सामान्यव्याप्तिः गृह्यते। नाम निखिलधूम निखिलवह्नि योः मध्ये तत्र व्याप्तिर्गृह्यते। इदं कथं सम्भवति वा इति एकवारं चिन्तयतु। इदानीम् अस्माभिरपि उच्यते बहुधा उच्यते किम् अत्र जगति ये नाम विश्वे ये मनुष्याः सन्ति तेषां करपादादिमत्वम् अस्ति इति मया उच्यते चेत् भवतां भवति वा इत्युक्तौ भवति नाम अवबोधः भवति। तत्र ऊहा अपि भवति जगति ये यावन्तः नाम मनुष्याः सन्ति इत्युक्तौ भवति। किन्तु चिन्तयन्तु तत्र सकलमनुष्यैः सह अस्माकं सन्निकर्षः नैव सम्भवति कदाचिदपि। इन्द्रियस्य सन्निकर्षः न सम्भवति असम्भावितमस्ति इदं। तर्हि कथं वा अस्माकं तत्र प्रत्यक्षज्ञानं भवति? अस्माकं तु अवबोधस्तु भवति खलु। कथं भवति इति चेत् अस्माकं तु केचन मनुष्याः इन्द्रियसन्निकृष्टाः भवन्ति। तर्हि इन्द्रियसम्बद्धज्ञानप्रकारीभूतं सामान्यम् इति अत्र स्वीक्रियते। तर्हि मम इन्द्रियसन्निकृष्टः कश्चित् मनुष्यः तत्र तदा कीदृशं ज्ञानं भवति? अयं मनुष्यः इति ज्ञानं भवति। तादृशज्ञाने मनुष्यः भवति विशेष्यं
मनुष्यत्वमिति जातिः भवति प्रकारः। तर्हि इन्द्रियसम्बद्धज्ञानं किम् अयं मनुष्यः इति ज्ञानं तत्र प्रकारीभूतं सामान्यं भवति मनुष्यत्वम्। इयं मनुष्यत्वजातिः सर्वत्र मनुष्येषु विद्यते वा न वा? अतः एतादृश मनुष्यत्वविषयकज्ञानमेव सन्निकर्षः अथवा मनुष्यत्वमेव सन्निकर्षः इति केचन वदन्ति, किन्तु इदं प्राचीनमतम्, इदं त्यज्यते अनन्तरम्। अतः मनुष्यत्वविषयकं ज्ञानमेव सन्निकर्षः, इयमेव प्रत्यासक्तिः, सामान्यलक्षणा प्रत्यासक्तिः, सामान्यविषयकज्ञानमेव प्रत्यासक्तिरित्यर्थः। तर्हि अनेन ज्ञानेन किं भवति? सामान्यलक्षणा प्रत्यासक्त्या तदाश्रयाणां निखिल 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 विषयाणां ज्ञानं भवति। तर्हि मनुष्यत्वविषयकज्ञानेन मनुष्यत्वाश्रयाणां सकल मनुष्याणां प्रत्यक्षं भवति। इदमेव सामान्यलक्षणा प्रत्यासक्तेः फलमस्ति। स्वाश्रय सकल विषयक प्रत्यक्षं भवति, अलौकिकं प्रत्यक्षं भवति। इदं सामान्यलक्षणा प्रत्यासक्तेः कार्यमस्ति। एवमेव धूमस्थलेपि इन्द्रियसम्बद्धं यज्ञानम् अयं धूमः इति ज्ञानं तादृशज्ञाने प्रकारीभूतं सामान्यं धूमत्वात्मकं तद्विषयकं ज्ञानं धूमत्वविषयकं ज्ञानमेव प्रत्यासक्तिः नाम सन्निकर्षः। तेन धूमत्वाश्रय निखिलधूमानामपि अलौकिकं प्रत्यक्षं भवति। एवं रूपेण एव वह्नेरपि निखिल इन्द्रियसम्बद्धं यत् ज्ञानं वह्निविषयकं ज्ञानं तत्र प्रकारीभूतं सामान्यं वह्नित्वात्मकं तद्विषयकज्ञानं वह्नित्वविषयकज्ञानमेव सन्निकर्षः। तेन ज्ञानेन च निखिल वह्नित्वाश्रयाणां निखिलानाम् अपि तत्र प्रत्यक्षं भवति इति। तेन निखिलधूम निखिलवह्निविषयकम् अलौकिकप्रत्यक्षं सम्भवति। ततः तदुत्तरं निखिलधूमाः निखिलवह्निव्याप्याः इति ज्ञानं सम्भवति। इत्येवं रूपेण सामान्यलक्षणाप्रत्यासक्तेः निरूपणं क्रियते। तत्र सामान्यलक्षणा धूमत्वादिरूपा तज्ज्ञानरूपा वा इति विकल्पतया एव उच्यते। अग्रिमग्रन्थेषु तत्र किञ्चित् विवरणं मुक्तावल्यादिषु भवति। तत्र सामान्यमेव प्रत्यासक्तिः इति वक्तुं नैव शक्यते, तत् ज्ञानमित्येव वक्तव्यम् इति तदानीं तत्र द्रष्टुं शक्यते। सामान्यं जातिः तज्ज्ञानं वा लक्षणं स्वरूपं विषयो वा यस्याः इति व्युत्पत्तेः इत्युच्यते। सा च नाम सामान्यलक्षणा प्रत्यासक्तिश्च आश्रयाणां निखिलधूमादीनाम् अलौकिकप्रत्यक्षे उपयुज्यते। इदं जातम्। इदं सामान्यलक्षणा प्रत्यासक्तेः निरूपणमस्ति। अनन्तरमस्ति ज्ञानलक्षणा प्रत्यासक्तिः। ज्ञानमेव तत्र प्रत्यासक्तिर्भवति। अनेन किं भवति? ज्ञानलक्षणा प्रत्यासक्त्या अतीत अनागत इतोपि किञ्चित् तत्र सामान्यलक्षणायाः एव निरूपणं क्रियते। अतीत अनागत धूमादिषु चक्षुस्संयोगादेरभावात् इन्द्रियाणाम् असन्निकृष्टानां प्रत्यक्षजनकत्वात्। तर्हि कुत्रोपयुज्यते? अतीत धूमादिषु अनागत नाम भविष्यत्काले उत्पत्स्यमान धूमादिषु च अस्माकम् इन्द्रियस्य सन्निकर्षः न सम्भवति। इन्द्रिय चक्षुस्संयोगादेरभावात् इन्द्रियाणाम् असन्निकृष्टानां प्रत्यक्षे इदं सामान्यलक्षणा प्रत्यासक्तिः तत्र उपयुनक्ति इति, तस्य उपयोगः भवति इति जातम्। अनन्तरं ज्ञानलक्षणा तु सुरभिचन्दनम् इति चक्षुषा उपनीतभाने सौरभेण चक्षुषः योग्यसन्निकर्षाभावात्। इदानीं कुत्रोच्यते इदमित्युक्तौ एकत्र नाम पूर्वं भवद्भिः कथम् आसीत् भवताम् अनुभवः इत्युक्तौ चन्दनखण्डं दृष्टं। चन्दनखण्डस्य गन्धः यः अस्ति सौरभं नाम सौरभं यदस्ति चन्दनस्य तत् पूर्वं ज्ञातं भवता। नाम चन्दनखण्डं कथं भवति इति ज्ञायते, तच्च नासिकायाः समीपे संस्थाप्य तस्य गन्धः कथं भवति इत्यपि ज्ञातं। तर्हि तत्र भवतां कथमस्ति इत्युक्तौ चन्दनखण्डस्य कीदृशगन्धः भवति इति पूर्वं प्रत्यक्षमस्ति, भवताम् अनुभवः अस्ति। अनन्तरं कदाचित् कालान्तरे दूरे चन्दनखण्डः दृष्टः। दूरे इति किमर्थम् उच्यते इत्युक्तौ घ्राणेन्द्रियस्य संयोगः नैव सम्भवति यदा यादृशस्थले। नाम चक्षुसंयोगस्तु चन्दनखण्डेन सह सम्भवति। चन्दनखण्डगतगन्धेन तु घ्राणेन्द्रियस्य सन्निकर्षः न सम्भवति यावति दूरे। नाम यावत् दूरे अस्ति चेत् एतादृशी स्थितिः अस्ति, तावत् दूरे चन्दनखण्डम् अस्ति। भवता चन्दनखण्डं दृष्टं, किमर्थं? चक्षुसंयोगस्तु चन्दनखण्डेन सह सम्भवति, अतः चन्दनमिति भवति। किन्तु पूर्वं भवताम् अनुभवः आसीत् चन्दनखण्डस्य कीदृशं सौरभं
अस्ति इति पूर्वं तु अनुभवः आसीत्। यतः तदा घ्राणस्य समीपे आनीय तत् तस्य प्रत्यक्षं जातं। तर्हि तत्र इदानीं कथमस्ति, चन्दनखण्डदर्शनेन सुरभिचन्दनम् इति प्रत्यक्षमेव भवति। तत्र सुरभि नाम किं, सुरभिगन्ध विशिष्टं विशिष्टः चन्दनखण्डः इति तस्य आशयः। तर्हि सौरभांशस्य कथं वा तत्र भानम् इति चेत्, इदानीं यदा चन्दनखण्डस्य दर्शनं भवति तदानीं भवद्भिः झटिति सुरभिगन्धः यः अस्ति तस्य स्मरणं जातं, पूर्वम् अनुभवः आसीत् इति कृत्वा। तत् स्मरणं किमस्ति, स्मरणं ज्ञानं खलु, सौरभविषयकं ज्ञानं। तर्हि सौरभविषयकं ज्ञानमेव तत्र प्रत्यासक्तिः, इयमेव ज्ञानलक्षणा प्रत्यासक्तिः इत्युच्यते। उपनीतभानम् इत्यनेनापि तदेव अभिप्रेतं। बहुत्र उपनीतभानमर्यादया उपनीतभान अत्रापि उपनीतभानमित्येव, चाक्षुषोपनीतभाने इत्युक्तं खलु। उपनीतभानं नाम तस्य भानम् उपनीतं नाम स्मृतम् इत्यादयः। तर्हि तद् ज्ञानेन किं भवति, ज्ञानलक्षणा प्रत्यासक्तिः। इदानीं किं, ज्ञानरूपा प्रत्यासक्तिरित्यर्थः। अत्र ज्ञानविषयिणी प्रत्यासक्तिरिति नापेक्षते, ज्ञानरूपा एव लक्षणा शब्दस्य प्रकृते स्वरूपमित्येव अत्र अर्थः अभिप्रेतः। तर्हि ज्ञानरूपा प्रत्यासक्तिः। अनेन किं भवति, ज्ञानलक्षणा प्रत्यासक्त्या यद्विषयकं ज्ञानं, ज्ञानमेव तत्र प्रत्यासक्तिः। ज्ञानं चेत् अवश्यं सविषयकं भवति। तथा च यद्विषयकं ज्ञानं प्रत्यासक्तिः अथवा सन्निकर्षः, तेन सन्निकर्षेण तद्विषयकम् अलौकिक प्रत्यक्षं जायते। इदानीं ज्ञानं किं विषयकम् इति चेत् सुरभिगन्ध विषय सौरभ विषयकं ज्ञानं। तेन ज्ञानात्मकेन सन्निकर्षेण कीदृश अलौकिक प्रत्यक्षं जायते, सौरभ विषयकमेव प्रत्यक्षम् अलौकिकं जायते। अतः सुरभिचन्दनम् इति पूर्वोक्तस्थले चन्दनस्य चन्दनखण्डस्य तु प्रत्यक्षं भवति इन्द्रियेण, इन्द्रियसन्निकर्षेण। सौरभस्य तावत् प्रत्यक्षं तत्र भवति ज्ञानलक्षणा प्रत्यासत्या इति तत्र उच्यते। ज्ञानलक्षणा तु सुरभिचन्दनमिति चाक्षुषोपनीतभाने सौरभेण चक्षुषः योग्यसन्निकर्ष अभावात् तदेव उच्यते। चक्षुरिन्द्रियेण भवति सुरभिचन्दनम् इति वक्तुं नैव शक्यते। सौरभेण चक्षुषः सन्निकर्षः न सम्भवति। रूपेणैव गुणेषु चक्षुषः रूपसंख्यादीनामेव खलु द्विन्द्रियग्राह्याः ये गुणाः भवन्ति, तैः सह एव रूपस्य चक्षुरिन्द्रियस्य सन्निकर्षः सम्भवति। सो गन्धेन तु अवश्यं नैव सम्भवति। तर्हि गन्धेन तु तत्र सन्निकर्षः न सम्भवति इत्यतः सुरभिचन्दनमिति चाक्षुषं सर्वांशे इति वक्तुं नैव शक्यते। तर्हि सौरभांशे तु प्रत्यक्षत्वं तु अङ्गीक्रियते। तत् कथम् इति चेत् ज्ञानलक्षणा प्रत्यासक्त्या अभावात्। एवं तृतीयमस्ति योगज प्रत्यासक्तिः। नाम योगेन नाम योगाभ्यासवशात् या शक्तिरुत्पद्यते, अतीत अनागत वर्तमान असन्निकृष्ट नाम अतीत अनागत असन्निकृष्ट विषयाणां प्रत्यक्षं संभवति, योगिनां संभवति। योगज प्रत्यासक्तिरिति योगजन्या इयं प्रत्यासक्तिः शक्तिः अस्ति। नाम इदमेव दिव्यदृष्टिः इति प्रायः अस्माभिरुच्यते। एवं योगिनां देशकाल विप्रकृष्ट पदार्थ प्रत्यक्षे योगज धर्म प्रत्यासक्तिरिति संक्षेपः। योगजः धर्मः तत्र प्रत्यासक्ति नाम योगाभ्यासवशात् तेषां पुण्यविशेषः उत्पद्यते इति उच्यते। तादृश पुण्यविशेषः एव तत्र सन्निकर्षः इति उच्यते। अनेन सन्निकर्षेण किं भवति इत्युक्तौ विप्रकृष्टाः ये पदार्थाः वर्तमानकाले इंद्रिय असन्निकृष्टाः, विप्रकृष्टाः दूरदेशेषु विद्यमानाः पदार्थाः वा भवन्तु, अतीत अनागताः वा विषयाः भवन्तु, नाम यैः सह इंद्रिय सन्निकर्षः न संभवति तेषामपि तत्र प्रत्येषां तु योगिनां तु प्रत्यक्षं भवति। कस्मात् भवति, योगज धर्मात्मक प्रत्यासत्या इति तत्र योगज प्रत्यासक्तिः इति उच्यते। इदमेव दिव्यदृष्टिः, दिव्यदृष्ट्या दृष्टम् इत्यादिकं व्यासमहर्षिः स्वीय दिव्यदृष्ट्या इत्यादिकं यत्र यत्र भवति तत्र सर्वत्रापि सा दिव्यदृष्टिः कथं भवति इत्युक्तौ न एवमेव अकस्मात् न भवति। तत्र योगाभ्यासवशात् नाम बहुधा तैः योगाभ्यासः कृतः स्यात् तेन सिद्धयः भवन्ति, सिद्धिः भवति, तद्वशात् तेषां स्फूर्तिर्भवति तत्र ज्ञायते। एवं दृश्यते च, नाम यथा अस्माभिः इन्द्रियैः अस्माकं प्रत्यक्षं यथा वा भवति तथा तेषां प्रत्यक्षं भवति इति पुराण इतिहासादिषु प्रसिद्धमस्ति। तच्च अङ्गीक्रियते। तत्र योगज प्रत्यासक्तिः कारणं भवति इति उच्यते। एवं रूपेण त्रिविध अलौकिक सन्निकर्षाणामपि निरूपणमत्र कृतं भवति।
इति प्रत्यासत्रिति संक्षेपः। तर्हि एवं रीत्या लौकिक अलौकिक भेदेन प्रत्यक्षं द्विविधम् इति निरूप्य अत्र समाप्यते। अनेन प्रत्यक्षखण्डस्य समाप्तिः।